नमस्कार मित्रमैत्रिणींनो, स्वागत आहे यूट्यूब चॅनलवर. आपण एक नवीन छानशी रांगोळी घेऊन आलेलो आहोत. त्यासोबतच गीतेच्या 3ऱ्या अध्यायातला 12व्या श्लोकापासून आपण सुरुवात करूयात. इष्टान भोगान हि ओ देवा दास्यन्ते यज्ञभाविताः तैर्दत्तान प्रदायैभ्यो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वगं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति यः अघायुरिन्द्रियारामो मोघं पार्थ स जीवति यस्यात्मरतिरेव स्यादात्मतुत्रश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते.